भाष्यप्रतिपादितं विभागं प्रतिपाद्य पुनरभिभूषणसारकारः वदति स्वयं भाष्यादिसिद्धं तदभेदं व्युत्पाद्य प्राचीनवैयाकरणोक्तविभागस्य अव्याप्ति अधिव्याप्त्यादिभिः तल्लक्षणस्य प्रायिकत्वं दर्शयति। समासस्तु चतुर्थेति प्रायोवादस्तथा परः योऽयं पूर्वपदार्थादिप्राधान्यविषयः सः भौतपूर्व्यात् सोऽपि रेखागवयादिवदस्थितः। स्वयमित्युक्ते भट्टोजीदीक्षितः स्वयं स्वस्य कारिकासु वदति इति आशयः। भाष्यासिद्धं तद्भेदं व्युत्पाद्य समासभेदं व्युत्पाद्य प्रतिपाद्य प्राचीनवैयाकरणोक्तविभागस्य अव्याप्त्यधिव्याप्त्यादिभिः तल्लक्षणस्य प्रायिकत्वं च दर्शयति। प्राचीनवैयाकरणैः विभागाः कृताः, तत्र लक्षणमपि उक्तमस्ति। तादृशलक्षणं पाणिनिना नोक्तं। पाणिनिना अविभावः, तत्पुरुषः, द्वन्द्वः, बहुव्रीहिः इति विभागः दर्शितः। एतेषु विभागेषु अनन्तर्भूताः समासाः सन्ति, तेषां साधनं सहसुभा इति सूत्रेण करणीयं। तत्र भाष्यकारेण सहसुभा इत्यत्र योगविभागं कृत्वा प्रतिपादनं कृतं। परन्तु पूर्वैः वैयाकरणैः तत्पुरुषादीनां यत् लक्षणमुक्तं तत् लक्षणविषये अपि अत्र विचारः क्रियते। तत्र वैयाकरणोक्तविभागः तत्पुरुषादिषु भवति। तादृशविभागस्य अव्याप्तिः क्वचिदस्ति, अतिव्याप्तिः क्वचिदस्ति। अतः तैः उक्तं पूर्वपदार्थप्रधानः अविभावः, उत्तरपदार्थप्रधानः तत्पुरुषः, उभयपदार्थप्रधानः द्वन्द्वः, अन्यपदार्थप्रधानः बहुव्रीहिः इति लक्षणं प्रायिकम् इति दर्शयति। समासस्तु चतुर्थेति प्रायोवादः तथा परः योऽयं पूर्वपदार्थादिप्राधान्यविषयः स च भौतपूर्व्यात् सोऽपि रेखागवयादिवदस्थितः। कारिका कारिकायाः व्याख्यानं भूषणसारे एव अस्ति। समासस्तु चतुर्था अविभाव तत्पुरुष द्वन्द्व बहुव्रीहि भेदात्। अयं प्रायोवादः भूतपूर्वः दृण्भूः काराभूः आयतस्तूः वागर्थायुव इत्याद्यसङ्ग्रहात्। एतादृशविभागेषु चतुर्षु भूतपूर्वः इत्यस्य अन्तर्भावः नास्ति। तत्र तन्तुः दृण्भूः काराभूः आयतस्तूः वागर्थाविव इत्यादीनाम् असङ्ग्रहः भवति। तथा पूर्वपदार्थप्रधानो अव्ययीभावः, उत्तरपदार्थप्रधानस्तत्पुरुषः, उभयपदार्थप्रधानो द्वन्द्वः, अन्यपदार्थप्रधानो बहुव्रीहि इत्यादिलक्षणमपि प्रायिकम्। किं कारणं एकैकं प्रतिपाद्यते। पूर्वपदार्थप्रधानः अव्ययीभावः इति लक्षणं प्रायिकम्। बहुषु अव्ययीभावोदाहरणेषु पूर्वपदार्थप्राधान्यं भवति। एवमपि तत्र अव्ययीभावप्रकरणे विहितेषु अपि केषुचित् समासेषु उत्तरपदप्राधान्यमपि दृश्यते, अन्यपदार्थप्राधान्यमपि दृश्यते। तत्र उदाहरणम् उक्त्वा व्यभिचारं दर्शयति। उन्मत्तगङ्गम्, उन्मत्ता गङ्गा यस्मिन् देशे तद् उन्मत्तगङ्गं, स देशः उन्मत्तगङ्गम् इत्युच्यते। तद् सूपप्रति
सूपस्य लेशः सूपप्रति उन्मत्तरङ्गमित्यत्र अन्यपदार्थप्राधान्यं सूपप्रति इत्यस्य सूपस्य लेशः सूपप्रति उत्तरपदार्थप्राधान्यम् अर्थविप्पली अर्थं विप्पल्याः अर्थविप्पली इति समासः अव्ययभावे नास्ति द्वित्राः द्वौ वा त्रयो वा एवञ्च बहुव्रीहिसमासे द्वित्राः इति शशकुशपलाशम् इति समाहारद्वन्द्वः एवञ्च तत्र परस्परव्यभिचारः अस्ति इति भूषणसारकारः तदेव तत्र वैयाकरणमतोन्मज्जने भट्टोजीदीक्षितेन उक्तं प्रायोवादः इति। तथा हि उन्मत्तरङ्गमित्यव्ययीभावे पूर्वोदार्थप्राधान्याभावाद् अव्याप्तिः अन्यपदार्थप्राधान्यात् बहुव्रीहिलक्षण अतिव्याप्तिश्च। उन्मत्तरङ्गमित्यत्र पूर्वदम् उत् इति पूर्वदम् उन्मत्त इति पूर्वदम् उन्मत्तशब्दस्य प्राधान्यं नास्ति अतः पूर्वोदार्थप्राधान्यं नास्ति। अन्यपदार्थः एव देशस्यैव नाम एवञ्च देशस्यैव तादृशदेशस्यैव प्राधान्यम् अतः बहुव्रीहिलक्षणं तत्र व्याप्नोति एवञ्च अतिव्याप्तिः। यद्यपि अव्ययीभावप्रकरणे उन्मत्तगङ्गम् इति समासस्य विधानमस्ति तथापि बहुव्रीहिलक्षणं तत्र युज्यते बहुव्रीहिलक्षणस्य अतिव्याप्तिः। किं कारणं समासविधायकं सूत्रम् अन्यपदार्थे च संज्ञायाम् इति। सूपप्रति इति अव्ययीभावे उत्तरपदार्थप्राधान्यात् तत्पुरुषलक्षण अतिव्याप्तिः अव्ययीभाव अव्याप्तिश्च। सूपस्य लेशः सूपप्रति लेशार्थे प्रति इति अव्ययं तद् उत्तरपदं भवति अतः उत्तरपदार्थप्राधान्यमस्ति एवञ्च तत्पुरुषलक्षणमेव उत्तरपदार्थप्रधानः तत्पुरुषः इति। अतः तत्पुरुषलक्षणस्य तत्र अतिव्याप्तिः अव्ययीभावलक्षणस्य पूर्वोदार्थप्राधान्यस्य अव्याप्तिश्च। समासविधायकं सूत्रं सुप्रतिना मात्रार्थे अर्थविप्पली इति तत्पुरुषे पूर्वोदार्थप्राधान्यसत्वाद् अव्ययीभावादिव्याप्तिः तत्पुरुष अव्याप्तिश्च अर्थं नपुंसकम् इति समासत्। समांशवाची अर्थशब्दः नपुंसकं भवति तद् समस्यते षष्ट्यन्तेन एवञ्च तत्पुरुषसमासः इति तत्पुरुष समासविधायके अधिकरणे प्रतिपादनात् अर्थं नपुंसकमिति। अतः अर्थविप्पली इत्यस्य पूर्वोदार्थप्राधान्यम् अव्ययीभावः नास्ति एवञ्च अव्ययीभावलक्षणस्य अतिव्याप्तिः तत्र तत्पुरुषलक्षणस्य अव्याप्तिश्च। विप्पल्याः पूर्वम् अर्थविप्पली एवं पूर्वकाय इत्यादौ द्रष्टव्यं पूर्वं कायस्य पूर्वकायः तत्पुरुषसमासे तत्पुरुषप्रकरणे एव समासः विहितः। द्वित्रा इति बहुव्रीहौ उभयपदार्थप्राधान्यात् द्वन्द्व अतिव्याप्तिः बहुव्रीहि अव्याप्तिश्च। द्वित्रा इति बहुव्रीहिसमासः परन्तु तत्र उभयपदार्थप्राधान्यमस्ति द्वौ वा त्रयो वा अतः द्वन्द्वसमासलक्षणं तत्र खडते बहुव्रीहिलक्षणं तत्र
न व्याप्नोति एवञ्च द्वन्द्वादिव्याप्तिः बहुव्रीह्यव्याप्तिश्च शशकुशपलाशमित्यादि द्वन्द्वे समाहार अन्यपदार्थप्राधान्यान् बहुव्रीह्यतिव्याप्तिः द्वन्द्व अव्याप्तिश्च अत्र समाहारद्वन्द्वे समाहारः अर्थः समाहारः समस्यमानपदानाम् अर्थेभ्यः भिन्नः अतः बहुव्रीह्यतिव्याप्तिः शशकुशपलाशमिति समाहारद्वन्द्वे द्वन्द्वलक्षणस्य अव्याप्तिः भवति उभयपदार्थप्राधान्यं तत्र न घटते सिद्धान्ते तु अव्ययीभावाधिकारपठितत्वम् अव्ययीभावत्वम् इत्यादि द्रष्टव्यम् अतिव्याप्ति अव्याप्त्यतिव्याप्ति दोषपरिहाराय यस्मिन् प्रकरणे समासविधायकसूत्राणि सन्ति तस्मिन् प्रकरणे एव तस्य समासस्य तत्र सायुधस्य समासस्य स्थानमिति कृत्वा तादृश अधिकरणेन समासस्य नाम निर्णीयते अतः अव्ययीभाव अधिकारपठितत्वम् अव्ययीभावत्वं तद्वत् तत्पुरुषाधिकारपठितत्वं तत्पुरुषत्वं द्वन्द्वाधिकारपठितत्वं द्वन्द्वत्वं द्वन्द्वसमासत्वं बहुव्रीह्यधिकारपठितत्वं बहुव्रीहिसमासत्वम् इति सर्वत्र द्रष्टव्यम् असम्भवश्चैषामित्याह भूषणसारः वदति असम्भवश्चैषाम् इत्याह भौतपूर्व्यादित्यादि रेखागवयादिनिष्ठ लाङ्गूलादेर्वास्तवपश्वलक्षणत्वाद् एतेषामपि न समासलक्षणत्वं बोधगता तु तद्वदेव स्यादिति भावः एतेषां लक्षणानाम् असम्भवः भौतपूर्व्यादित्युक्ते पूर्वं भूतः भूतपूर्वं भूतपूर्वमेव भौतपूर्वं भौतपूर्व्यात् इत्यत्र वृत्तेः समासवृत्तेः पूर्वं यस्य प्राधान्यं स्वीकृतं तादृश प्राधान्यं ज्ञात्वा तदनुसारेण समासस्य लक्षणम् अत्र क्रियते तादृशलक्षणं सर्वत्र न घटते इति तत्र असम्भवः कथमित्युक्ते रेखागवेन्यायेन चित्रकारः रेखाभिः गवयस्य चित्रं करोति तत्र चित्रे लाङ्गूलादि अस्ति एवञ्च गवेर्निष्ठलाङ्गूलादि वास्तविकगवयस्य लाङ्गूलं नास्ति तादृशस्य लाङ्गूलस्य सम्यक् लक्षणं नास्ति परन्तु चित्रं दृष्ट्वा रेखाभिः लिखितस्य गवयरूपस्य गव्याकारस्य चित्रं दृष्ट्वा गवयस्य ज्ञानं भवति अस्माकं सत्यमेव परन्तु रेखागवयः गवयस्य लक्षणं न यतः गवयस्य यद्यदस्ति तत्सर्वं तत्र नास्ति केवलं तत्र सूचकमेव तद् एवञ्च बोधकता यथा रेखागवयस्य तथा अवीभावादि लक्षणानाम् अपि अस्ति परन्तु
समग्रं लक्षणं नास्ति इति आशयः। यतः तत्र लक्षणस्य अव्याप्तिः भवति, क्वचित् अतिव्याप्तिः भवति इति। पुनः पूर्णसारे उच्यते न तु पूर्वोदार्थप्राधान्यादिसमासे सुवचं तथा हि समर्थः पदविधिः इति सूत्रे भाष्यकारैः अनेकधा उक्तेषु अपि पक्षेषु जगत्स्वार्थपक्षयोः एव एकार्थीभावव्यपेक्षारूपयोः पर्यवसानं लिप्यते। तत्र अजगत्स्वार्थपक्षे उक्तव्यवस्था न असम्भविनी इत्याशङ्कां मनसि कृत्य आह जगत्स्वार्थे द्वे वृत्ति ते पुनस्तृता भेदः संसर्ग उभयं वेदि वाच्यव्यवस्थितेः। पूर्वपदार्थप्राधान्यादि समासे सुवचं नास्ति। समर्थपदविधिः इति सूत्रे भाष्यकारैः अनेकधा पक्षाः उक्ताः। जगत्स्वार्था अजगत्स्वार्था वृत्तिः इति वृत्तेः पक्षद्वयम् उक्तम्। एवञ्च पक्षस्य एकार्थीभावव्यपेक्षारूपयोः पर्यवसानं भवति। अर्थात् जगत्स्वार्था इत्यस्य एकार्थीभावे पर्यवसानम्, अजगत्स्वार्था इत्यस्य व्यपेक्षायां पर्यवसानं। तत्र जगत्स्वार्था अजगत्स्वार्था वस्तुतः जहति पदानि स्वार्थान् यस्यां सा जगत्स्वार्था, न जहति पदानि स्वार्थान् यस्यां सा अजगत्स्वार्था। विग्रहः करणीयः जगत् स्वं पदं यं सः जगत्स्वः। जगत्स्वः अर्थः यस्याः सा जगत्स्वार्था। न जगत्स्वार्था अजगत्स्वार्था, अथवा न जगत् स्वं पदं यं सः अजगत्स्वः, अजगत्स्वः अर्थः यस्याः सा अजगत्स्वार्था। एवञ्च वृत्तिद्वयं कल्पितं। तत्र वस्तुतः तत्र पक्षद्वयस्यापि एकार्थीभावे एवञ्च जगत्स्वार्था वृत्तिः इत्युक्ते सति समासस्य एकार्थीभावः एकः अर्थः सम्पद्यते। एवञ्च समस्यमानपदयोः भिन्नौ अर्थौ तयोः स्वकीय अर्थौ स्तः, परन्तु समस्तपदस्य एक एव अर्थः। अत एव एकार्थीभावः इत्युच्यते। पांसूदकवत् उदके पांसवः अपि सम्मिश्राः भवन्ति, परन्तु पृथक् ग्रहणं न शक्यं। तद्वदेव अत्र पदद्वयस्य परस्परं संश्लेषः भवति। अर्थः पृथक् न, परन्तु एकः अर्थः। समासे शक्तिः पृथक्पदयोः न, पृथक्पदयोः शक्तेः भिन्ना शक्तिः एका, समासस्य एका शक्तिः, समस्तपदस्य एका शक्तिः। एवं कारिका जगत्स्वार्थे द्वे वृत्तिद्वयं ते पुनस्तृथा। पुनः तत्र भेदः संसर्ग उभयं वेदी वाच्यव्यवस्थितेः।
സമസ്തപദേ കഥം സമസ്തപദേ പദാർത്ഥയോः തത്ര സമസ്തപദാർത്ഥയോः सम्बन्धविषये उच्यते भेदः वा संसर्गः वा उभयं वा। इदानीं राज्ञः पुरुषः राजपुरुषः, तत्र राजपुरुषः इति समासे पूर्वपदम् अस्ति राजपदम्, उत्तरपदमस्ति पुरुषपदम्, एवञ्च तत्र राज्ञः पुरुषः इति विग्रहवाक्ये पृथक् वाक्ये वाक्यमस्ति, वाक्ये व्यपेक्षा अस्ति। पृथक् उपस्थितयोः पदयोः भिन्नयोः एव तत्र भेदः अस्ति। एवञ्च तत्र तयोः परस्पर आकाङ्क्षा भवति, सा आकाङ्क्षा व्यपेक्षा भवति। व्यपेक्षा एवञ्च व्यपेक्षा अस्ति सामर्थ्यम्। इदानीं वाक्यमपि पदयोः अथवा पदानां वा योगेन तत्र अर्थस्य योगः सामर्थ्यं, तर्हि एव वाक्यमपि भवति, अन्यथा नास्ति। एवं तर्हि राज्ञः पुरुषः इति वाक्यं तत्र उभयोः पदयोः परस्परम् आकाङ्क्षा अस्ति, तत्र व्यपेक्षा इत्युच्यते। समस्ते पदे तु तत्र एकार्थीभावः न तु व्यपेक्षा। एवञ्च संसृष्टः अर्थः तत्र भवति। पुनः समासे अवयवार्थस्यापि प्रतीतिः अस्ति क्वचित्, परन्तु तादृशपदस्य पृथक् स्थितिः नास्ति, तदेव तत्र प्रतिपादनेन स्पष्टं भवति। जहति पदानि स्वार्थं यस्यां सा जहत्स्वार्था वृत्तिः। पदे वर्णवद् वृत्तौ पदानाम् आनर्थक्यम् इत्यर्थः। पदे वर्णाः अनर्थकाः। वर्णाः सर्वेपि सङ्गताः सन्तः एकमेव अर्थं प्रतिपादयन्ति। एकस्मिन् पदे बहवः वर्णाः भवन्ति, तत्र वर्णानां पृथगर्थाः न सन्ति। सङ्गताः वर्णाः एकमेव अर्थं प्रतिपादयन्ति। तद्वत् पदानां वृत्तौ आनर्थक्यं। वृत्तौ पदानि सन्ति, परन्तु पदानाम् अर्थः नास्ति। एकैकस्य पदस्यापि अर्थः न स्वीक्रियते। एवञ्च अनर्थक्यम् इत्याशयः। भूषणसारकारः वदति अयं भावः समासशक्त्यैव राजविशिष्टपुरुषभानसम्भवे न राजपुरुषपदयोरपि पुनस्तद्बोधकत्वं कल्प्यम्। ऋषभ यावकादिपदेषु वृषादिपदानाम् इव। समासशक्त्या समासस्य एका शक्तिः तया शक्त्या राजविशिष्टपुरुषभानं राजसम्बन्ध्यभिन्नपुरुषः इति ज्ञानं राजपुरुष इत्यस्मात् लभ्यते। एवञ्च राजपुरुष इति समस्तपदात् लभ्यते इति कृत्वा राजपुरुषयोः पुनः तद्बोधकत्वं न कल्पनीयमस्ति। तत्र राजपुरुष इति पदद्वयम् अर्थं बोधयति नास्ति। राजपुरुष इति
योगः एव अर्थं बोधयति। अतः राजपुरुषशब्दे एका शक्तिः स्वीकर्तव्या, राजपुरुषशब्दयोः पृथक् पृथक् शक्तिः न कल्पनीया। कथं? वृषभ यावकादिपदेषु वृषादिपदानाम् इव वृषभशब्दः अस्ति। वृषभशब्दे विद्यमानभागः वृष इति, तस्य तत्र अर्थः नास्ति। वृषभ इति शब्देन एकः अर्थः बोध्यते, न तत्र अंशभूतेन वृष इत्यनेन अर्थः न बोध्यते। तद्वत् यावकशब्देपि एवमेव याव इत्यस्य अर्थो नास्ति। एवम् अन्यथा राजपदेन विग्रहवाक्ये इव राज्ञः स्वातन्त्र्येण उपस्थितिसत्त्वात् ऋद्धस्य राज्ञः पुरुषः इत्यत्रैव ऋद्धस्य राजपुरुष इत्यस्य आपत्तेः इति। राजपदेन विग्रहवाक्य अस्ति राज्ञः पुरुषः, तत्र राज्ञः पुरुषः इति वाक्यं तर्हि ऋद्धस्य राज्ञः पुरुषः इति प्रयोगः सम्भवति। परन्तु तादृशरीत्या स्वातन्त्र्येण उपस्थितिः, अर्थस्य उपस्थितिः राजपुरुष इत्यत्र नास्ति। अतः राजपुरुष इत्यत्र ऋद्धस्य इति विशेषणं न खडते, न सम्बध्यते। यदि पृथक् समस्तपदेपि पदैः पृथक् अर्थः बोध्यते तर्हि तत्र पृथक् पदार्थे विशेषणपदार्थस्य योगः स्यात्। एवं राज्ञः पुरुषः ऋद्धस्य राज्ञः पुरुषः इति प्रयोगवत् ऋद्धस्य राजपुरुषः इति प्रयोगापत्तिः न च तादृशप्रयोगः इष्टः। अतः समासे पृथक् शक्तिः एव स्वीक्रियते, अवयवार्थस्य तत्र भानं नास्ति इति आशयः। अजहदिति जहत्स्वार्था अजहत्स्वार्था। जहत्स्वार्थायाः लक्षणं प्रथमं तत्र भूषणसारे एव उक्तम्। इदानीम् अजहत्स्वार्था वृत्तेः लक्षणमुच्यते। न जहति पदानि स्वार्थं यस्यां सा अजहत्स्वार्था। पदानि स्वार्थं न त्यजन्ति। अयम् अभिप्रायः राजपुरुषादिसमासादौ न अतिरिक्ता शक्तिः कल्पकाभावात् क्लिप्तराजादिपदादेव अर्थोपस्थितिसम्भवे तल्कल्पनस्य गौरवपराहतत्वाच्च कृष्णसारवाक्यम्। एवञ्च अजहत् स्वार्था वृत्तिः भवति समासः इत्युच्यते तर्हि कथमस्ति? पदानि स्वार्थं न त्यजन्ति। एवञ्च राजपुरुषसमासे राजशब्दः अस्ति, तद्वद् पुरुषशब्दः अस्ति। तत्र क्लिप्तः अर्थः अस्ति। राजशब्दस्य क्लिप्तः अर्थः अस्ति, पुरुषशब्दस्यापि क्लिप्तः अर्थः अस्ति। एवञ्च तादृशपदादेव क्लिप्तस्य अर्थस्य उपस्थितिः सम्भवति। एवं तर्हि नूतनशक्तेः कल्पनं किमर्थम्? एवञ्च अवयवपदानां शक्त्या एव समस्तस्यापि अर्थः लभ्यते तर्हि तादृशगौरवे तादृश कल्पने गौरवमस्ति। एवं तादृशकल्पनं गौरवेण पराहतं भवति। क्लिप्तशक्तित्यागः अपि अप्रामाणिकः कल्प्येत। तथा च आकाङ्क्षादिवशात् क्लिप्तशक्त्यैव विशिष्टार्थबोधः।
विशिष्टार्थस्य बोधः भवति समासे राजसम्बन्धिपुरुषे इति बोधः भवति तादृशबोधः विशिष्टार्थबोधः आकाङ्क्षादिवशात् एव समासे आकाङ्क्षावशात् भवति एवञ्च अवयवभूतस्य शब्दस्य अर्थः तत्र भवति राज्ञः राजसम्बन्धः पुरुषः एवं तत्र आकाङ्क्षावशात् राजसम्बन्धिपुरुष इत्यर्थबोधः भवति इति अतः व्यपेक्षा अस्ति व्यपेक्षा एव केचित् स्वीकुर्वन्ति अयमेव व्यपेक्षापक्षो व्यपेक्षापक्षः तथा आकाङ्क्षादिवशात् क्लिप्तशैः विशिष्टार्थबोधः अयमेव व्यपेक्षापक्षो मतान्तरत्वेन भाष्यकारैरुक्तः न चात्र मते समासे ऋत्वस्येति विशेषणान्वयापत्तिः एवं तर्हि तत्र विशेषणान्वयः सम्भवति वा न वा एतादृशपक्षः स्वीक्रियते तर्हि अजगत्वार्थावृत्तिरेव समासः इति स्वीक्रियते तर्हि पूर्वोक्तरीत्या अवयवपदादेव अर्थबोधः एवञ्च अवयवपदस्य यः अर्थः क्लिप्तः अस्ति सः अर्थः भवति तत्र विशेषणम् अपि युज्यते इति चिन्ता स्यात् एवञ्च आशङ्का तादृश आशङ्का न करणीया उच्यते किं सविशेषाणां वृत्तिर्न वृत्तस्य वा विशेषणयोगो न इति वार्तिकात् वार्तिकेन तत्र बन्धनं कृतमस्ति एवं किं तत्र एवं तर्हि तत्र परिहारः तत्र कृतः वार्तिकेन सविशेषाणां वृत्तिर्न ऋद्धस्य राज्ञः पुरुषः इति ऋद्धस्य विशेषणे पृथक् स्थिते राज्ञः पुरुषः इत्यत्र समासः नैव भवति एवञ्च सविशेषणानां वृत्तिर्न तद्वत् वृत्तस्य वा विशेषणयोगो न वृत्तस्य समासे कृते समस्तस्य विशेषणयोगो नास्ति एवञ्च राजपुरुषः इति समस्तपदे विद्यमानस्य राजशब्दस्य विशेषणयोगः नास्ति विशेषणम् अन्वये तर्हि तत्र विशिष्टार्थे योग अन्वेति समासेन यः विशिष्टः अर्थः प्रतिपाद्यते तत्र विशेषणस्य योगः सम्भवति परन्तु समास अवयवभूतपदानाम् अर्थे विशेषणं न अन्वेति तथा च एतन्मतवादिनां पूर्वोत्तरपदार्थसत्वात् पूर्वोदार्थप्रधानम् इत्यादि व्यवस्था सुपपादेति भावः एवञ्च तस्मिन् पक्षे व्यपेक्षा एव समासे भवति इति पक्षे पूर्वदेन एव अर्थः प्रतीयते इति कृत्वा तत्र पूर्वपदार्थप्राधान्य अवीभावी उत्तरपदार्थप्राधान्यं तत्पुरुषे इत्यादि प्रतिपादयितुं शक्यते एवञ्च तस्मिन् मतेपि वृत्तौ पदानि स्वार्थं न त्यजन्ति इति पक्षेपि तादृशपूर्वोक्तलक्षणं साधयितुं शक्यते जगत्स्वार्थावृत्तौ साधयितुं न शक्यते पूर्णतया परन्तु अजगत्स्वार्थावृत्तौ पूर्वोदार्थप्रधानः अवीभावः इत्यादि लक्षणं समर्थयितुं शक्यते उपवादयितुं शक्यते इति आशयः पुनः वृत्तिभेदस्य निरूपणं भूषणसारकारः वदति प्रसंगाद् वृत्तिभेदमपि निरूपयति
ते पुनरिति ते वृत्ति पुनः त्रिधा इति ते पुनः द्वे अपि वृत्ति त्रिविधे वाच्यस्य त्रैविध्यात् अर्थस्य त्रैविध्यात् त्रिधा एवञ्च जगत्स्वार्थावृत्तिः जगत्स्वार्थावृत्तिः इत्युभयमपि द्विविधं वाच्यस्य अर्थस्य वैचित्र्यात् वाच्यं किं तत्र वाच्यमेवाः भेदः पुनः संसर्गः उभयं वा इति भेदः अन्योन्याभावः तथा च राजपुरुष इत्यादौ अराजकीयभिन्नः इति बोधः अराजकीयभिन्नः पुरुषः इति वाच्यः अस्य भेदस्य अवाच्यत्वे च राजपुरुषसुन्दरः इति वद राजपुरुषो देवदत्तस्य इति च प्रयोगः आपद्येत राजपुरुषः इत्यत्र समासे अराजकीयभिन्नः राज्ञः भवति ततः भिन्नस्य नास्ति पुरुषः इति अर्थः अपि लिप्यते अन्यथा राजपुरुषः सुन्दरः इति यथा प्रयुज्यते तथा देवदत्तस्य च इति प्रयोगः स्यात् यदि तादृशार्थः नास्ति तर्हि राजपुरुषः अराजकीयभिन्नः पुरुषः राजपुरुषः एवम् अर्थः अस्ति इति कारणेन देवदत्तस्य इति कथयितुं न शक्यते देवदत्तस्य च इति कथयितुं न शक्यते तदर्थं तत्र भेदः अपि अर्थः स्वीकर्तव्यः तस्य वाच्यत्वे भेदस्यापि वाच्यत्वे तद्विरोधात् नैवं प्रयोगः तद्विरोधः भवति देवदत्तस्य च इति उच्यते तर्हि अराजकीयभिन्न इत्यस्य अर्थस्य विरोधः भवति अतः तादृशप्रयोगः नास्ति राजसम्बन्धवान् इत्येव शाब्दभानं भेदस्तु उत्तरकालम् उपतिष्ठते इत्याशयेन आह संसर्गः भेदः वा संसर्गो वा अथवा उभयं वा इति स्वीक्रियते भेदः स्वीक्रियते एवञ्च राजपुरुषः इत्यत्र राजशब्दे कथं अर्थः राजसम्बन्धवान् इत्यर्थः शाब्दभानम् एवं भवति राज्ञः पुरुषः इत्यत्र राज्ञः इत्यस्य राजसम्बन्धः अर्थस्तर्हि राज इत्यस्य अत्र पूर्वपदेन राजसम्बन्धवान् इति शाब्दज्ञानं भवति एवञ्च शाब्दभानम् एवमेव पुनः भेदः नाम अराजकीयात् भेदः भवति तादृशभेदस्तु तदुत्तरकालम् एव उपतिष्ठते प्रथमं राजसम्बन्धवान् इति राजसम्बन्धवान् पुरुषः इति बोधः तदनन्तरमेव तत्र राजसम्बन्धी भिन्नः अस्ति तादृशभेदः अस्ति अत्र इत्येव ज्ञायते अतः प्रथमं संसर्गः उपतिष्ठते तदनन्तरं तु अन्योन्याभावरूपः भेदः अपि बुध्यते विनिगमनाविरहम् अस्वामिकेऽपि राजपुरुषे इत्यादि प्रयोगावत्तिञ्च मनसि कृत्वा
उभयं वाच्यमित्याह। एवं तर्हि विनिगमनाविरहः अस्ति। पुनः अस्वामिकेऽपि राजपुरुषः इति प्रयोगावृत्तिः। राज्ञः राजस्वामिकः पुरुषः राजपुरुषः, परन्तु अन्यस्मिन् पुरुषेपि राजस्वामिकभिन्ने पुरुषेपि प्रयोगापत्तिः कदा स्यात् केवलं संसर्गे एव अर्थस्तर्हि इति मनसि कृत्वा उभयं वाच्यम् एवञ्च अन्योन्याभावः अपि तत्र वाच्यः, भेदः अपि वाच्यः, पुनः संसर्गः अपि वाच्यः। एवञ्च शाब्दबोधः कीदृशः तथा च अराजकीयभिन्नो राजसम्बन्धवांश्च अयमिति बोधः। राजपुरुष इत्युक्ते अराजकीयभिन्नः राजसम्बन्धवान् पुरुषः इति बोधः। एवमेव शब्दबोधः अस्ति। राजपुरुष इत्यत्र राजभिन्नः राजभिन्नसम्बन्ध्याभिन्नः राजसम्बन्धवान् एव राजपुरुषः। राजा अस्ति, तस्मात् भिन्नः, तेन सम्बन्धः अस्य नास्ति इति आशयः। पुनः भूषणसारे मूलं व्यपेक्षावादस्य एवं युक्तिभाष्यविरुद्धत्वात् तन्मूलकः पूर्वोदार्थप्रधान इत्याद्युत्सर्गोऽपि अयुक्तः। विपेक्षावादिनां वादः अस्ति। विपेक्षावादिनां वादः युक्तिविरुद्धः, भाष्यविरुद्धः, एवञ्च तन्मूलकमेव पूर्वपदार्थप्रधानम् पूर्वपदार्थप्राधान्यं तत्पुरुषे, पूर्वपदार्थप्राधान्य विभावे उत्तरपदार्थप्राधान्यं तत्पुरुषे इत्यादि वादः। परन्तु तादृशवादः उत्सर्गः इति स्वीकृत्य अपवादः अपि स्वीकर्तुं शक्यते। एवञ्च उत्सर्गः अयुक्तः, किन्तु रेखागवेन्यायेन उत्सर्गोऽपि परम्परैव बोधकः। परन्तु परम्परया एव अस्ति रेखागवेन्यायेन इति। परम्परया यः अस्ति तेनापि बोधः भवितुमर्हति इति परम्पराप्राप्तः उत्सर्गत्वेन स्वीकरणीयः, स्वीकर्तुं शक्यते इति उच्यते। एवञ्च तत्र एवम् आशयेन कश्चित् वदति तर्हि तत्रापि समाधानम् उच्यते। समासे खलु भिन्नैव शक्तिः पङ्कजशब्दवत्। समासे खलु भिन्नैव शक्तिः पङ्कजशब्दवत्। पङ्के जायते, पङ्के जातं पङ्कजं। पङ्कजमित्युक्ते पङ्के जातमिति व्यपेक्षया यः अर्थः लिप्यते, अवयवशक्त्या यः अर्थः लिप्यते, सः अर्थः तत्र नास्ति। अतः पङ्कजशब्दस्य भिन्ना शक्तिः स्वीक्रियते। एवञ्च अधिकस्पष्टतया प्रतिपादयितुमेव पङ्कजशब्दः अत्र उक्तः। पङ्कजमिति नाम अस्ति, विग्रहः अपि पङ्के जायते इति। परन्तु पङ्कजं सदा पङ्के जातं नास्ति। जलजमिति व्यवहारः अस्ति, जले जातमिति। जले जातं सर्वं जलजं न भवति, पङ्के जातं सर्वं पङ्कजं न भवति, पङ्कजं सर्वमपि पङ्के जातं नास्ति। एवञ्च तत्र अवयवशक्त्या अर्थनिर्णयः नास्ति। अतः समासस्य एका भिन्ना शक्तिरस्ति। अत एव उच्यते समासे खलु भिन्नैव शक्तिः पङ्कजशब्दवत्।
ബഹൂനാം വൃത്തിധർമാണാം വചനൈരേവ സാസനേ സ്യാൻ മഹത് ഗൗരവം തസ്മാത് ഏകാർത്ഥീഭാവ ആശ്രിതഃ. ബഹൂനാം വൃത്തിധർമാണാം വചനൈരേവ സാധനേ സ്യാത് മഹത് ഗൗരവം തസ്മാത് ഏകാർത്ഥീഭാവ ആശ്രിതഃ. एवं बहूनावृत्तिधर्माणां तत्र समास इति वृत्तिमात्रोपलक्षणम्. एवञ्च वृत्तिमात्र इत्युक्ते पञ्चवृत्तयः सन्ति. कृत्तत्वसमासैकशेष सनाद्यन्तसाधुरूपाः पञ्चवृत्तयः इति वयं वदामः. तत्र यथायथं स्वीकारः. अत्र समासे खलु भिन्नैव शक्तिः इत्यत्र समासे इति कथनं केवलं समासस्य न सर्वासां वृत्तीनां पञ्चानां वृत्तीनाम् उपलक्षणत्वेन समासे इत्युक्तम्. समर्थः पदविधिः इत्यत्र पदमुद्दिश्य यो विधीयते समासादिः सः समर्थः. समर्थः नाम संगतानाम् अर्थानामेव, अर्थात् संगतार्थानां पदानामेव वृत्तिः भवति. विग्रहवाक्याभिधाने शक्तः सन् साधुरिति सूत्रार्थस्य भाष्यात् लाभात्. पदोद्देश्यकविधित्वञ्च कृत्तत्वसमासैकशेषसनाद्यन्तसाधुरूपासु पञ्चस्वपि वृत्तिषु अस्त्येव. पदोद्देश्यकविधित्वं समर्थः पदविधिः इत्यादि विधित्वं कृत्तत्वसमासैकशेषसनाद्यन्तसाधुरूपासु पञ्चस्वपि वृत्तिषु अस्ति. अतः तत्र सर्वत्रापि एवं ज्ञातव्यम्. अवयवशक्तेः भिन्ना शक्तिः वृत्तिषु स्वीक्रियते. क्वचित् एतादृश शक्त्या यः अर्थः स्वीक्रियते तेन साकम् अवयवार्थस्यापि प्रतीतिः स्यात्. एवञ्च अवयवार्थसहितवृत्त्यर्थः समासादिवृत्त्यर्थः क्वचित् प्रतीयते इति तु अन्यत्. शक्त्यस्वीकर्तॄणां व्यपेक्षावादिनां मते दूषणं शक्तिसाधकमेवेत्याशयेनाह पङ्कजशब्दवदिति. पङ्कजनिकर्तुरपि योगादेव उपस्थितौ तत्रापि समुदायशक्तिर्न सिद्ध्यत्. न च पद्मत्वरूपेण उपस्थितये सा कल्प्यते इति वाच्यं. चित्रग्वादिपदेपि स्वामित्वेन उपस्थितये तत्कल्पना आवश्यकत्वात्. लक्षण एव तथोपस्थितिरिति लक्षण एव तथा उपस्थितिरिति चेत् पङ्कजपदेपि सा सुवच. एवं रथकारपदेपि तथा च वर्षासु रथकारो अग्निम् आदधीत इत्यत्रापि विना लक्षणां क्लुप्तयोगेन ब्राह्मणादिविषयदैव उपपत्तौ तत्कल्पनां कृत्वा जातिविशेषस्य अधिकारित्वं प्रकल्प्य अपूर्वविद्याकल्पनमपि अयुक्तं स्याद्ति भावः. एवं विपेक्षावादिनां मते दूषणं शक्तिसाधकम् एव पङ्कजशब्दोदित्युक्तं. पङ्कजनिकर्तुः योगादेव उपस्थितौ तत्रापि समुदायशक्तिर्न सिद्ध्यत्. न च पद्मत्वरूपेण उपस्थितिये सा कल्प्यते इति वाच्यं. चित्रग्वादिपदे स्वामित्वेन उपस्थितये तत्कल्पना आवश्यकत्वात्. चित्रगुः इत्यत्र चित्राः गावः यस्य सः इत्यत्र स्वामित्वेन उपस्थितये तत्र कल्पना आवश्यकी. एवञ्च अवयवार्थस्य कल्पना अपि चित्रगु
चित्रकवीणां स्वामी चित्रगुः लक्षणया अस्ति चेत् पङ्कजपदेपि लक्षणया इति कथयितुं शक्यते। रथकारः इत्यत्र रथं करोति रथकारः, तत्र रथकार इत्यत्र जातिविशेषस्य स्वीकारः, जातिविशेषवाचकः रथकारशब्दः, तत्रापि विशेषशक्तिः स्वीकर्तव्या। रथं करोति कश्चन ब्राह्मणः तर्हि रथकारः इति न प्रयोगः अस्ति। एवञ्च रथकारो अग्निमादधीत वर्षासु इत्यत्र रथकारः यः रथं करोति इति यौगिकार्थः न स्वीकर्तव्यः, अपि तु समस्तपदस्य कश्चन अर्थः स्वीकर्तव्यः, समस्तपदस्य अर्थः अस्ति। पुनः साधकान्तरमः बहूनाम् इति, बहूनां वृत्तेः धर्माः विशेषणलिङ्गसङ्ख्यादि संख्याद्ययोगादयः वचनैः साधने गौरवमित्यर्थः। वृत्ते धर्माः विशेषणलिङ्गसङ्ख्याद्ययोगादयः तेषां वचनैः साधने गौरवम्। वृत्तिः भवति, एवञ्च वृत्तेः धर्माः के, एवञ्च वृत्त्या किं किं लभ्यते, एवञ्च वृत्तेः स्वभावाः के इत्युक्ते तत्र वृत्तेः अवयवभूतस्य पदस्य अर्थे लिङ्गसङ्ख्यादि विशेषणं लिङ्गं संख्या इत्यादीनां योगः नास्ति। एवञ्च तादृश विशेषणादीनाम् अयोगः वचनैः तत्र शास्त्रवचनैः साधनीयः, तर्हि तत्र तद्वक्तव्यमिति गौरवमस्ति। परन्तु विशिष्टशक्तिः स्वीक्रियते तर्हि तत्र विशिष्टा शक्तिः अवयवशक्तिर्नास्ति इत्यतः तत्र अवयवार्थे विशेषणस्य योगः नास्ति। अयं भावः विशिष्टशक्त्यस्वीकारे राज्ञः पुरुषः इत्यत्रैव राजवृष इत्यत्रापि स्यात् विशेषणाद्यन्वयः। राजवतेन स्वतन्त्रोऽवस्थितिसत्त्वात् विभाषावचनं च समासनियमवारणाय कार्यम्। एवं तत्र राजवृषः इत्यत्र विशेषणाद्यन्वयः भवेत् यदि विशिष्टशक्तिः न स्वीक्रियते। समासे समस्तपदे विशिष्टशक्तिः न स्वीक्रियते तर्हि अवयवात् अर्थबोधः भवति इति कारणेन राज्ञः पुरुषः इत्यत्र यः अर्थः ज्ञायते स एव अर्थः राजवृषे राजशब्देन, अतः राजवृषे विशेषणयोगः स्यात् इति दोषः। स्वतन्त्र उपस्थितिः राजशब्दात् स्वतन्त्रार्थस्य बोधः, अतः तत्र विशेषणम् अन्वेति इति दोषः स्यात्। एवं तर्हि विभाषावचनेन तत्र विभाषाकरणं किमर्थमित्युक्ते विभाषावचनं च समासनियमवारणाय कार्यमस्ति। एवञ्च समस्त एव प्रयोगः भवेत् इति वारणार्थमेव तत्र विभाषावचनम्। ननु सविशेषणानाम् इति वचनात् न विशेषणाद्यन्वयः। विभाषावचनं च कृतनैवेत्याशङ्कां समाधत्ते वचनैरेवेति न्यायसिद्धमेव सूत्रं व्यपेक्षाविवक्षायां वाक्यस्य एकार्थीभावे समासित्स्येति स्वभावत एव प्रयोगनियमसम्भवात्। सविशेषणेत्यपि विशिष्टशक्तौ राज्ञः पदार्थैकदेशतया अन्वयासम्भवात् न्यायसिद्धमिति भावः। अतः एव व्यपेक्षापक्षमुद्भाव्य
अथैतस्मिन् व्यपेक्षायां सामर्थ्ये यो असौ एकार्थीभावकृतो विशेषः स वक्तव्यः इति भाष्यकारेण दूषणम् उक्तम्. अत्र यद् वचनं कृतं तद् वस्तुतः न्यायसिद्धमेव. व्यपेक्षा रीत्या व्यपेक्षा न स्वीक्रियते, तत्र एकार्थीभावः स्वीक्रियते इत्यतः न्यायसिद्धमेव. तत्र विभाषावचनमस्ति, तर्हि विभाषावचनं न्यायसिद्धस्य एव प्रतिपादनमेव अस्ति. एवञ्च सविशेषणानां न्यायः अपि एवं प्राप्तस्यैव. एवञ्च विशेषविधानं न एतादृश रीत्या लब्धस्य विशेषशक्तिरस्ति इति कारणेन लब्धस्य अर्थस्यैव व्याख्यानं तत्र भवति. अत एव व्यपेक्षा सामर्थ्यमित्येके इति पक्षे व्यपेक्षायां सामर्थ्ये योऽसौ एकार्थीभावकृतो विशेषः स वक्तव्यः इति तत्र भाष्यकारेण दूषणम् उक्तम्. अतः तत्र समस्तपदे व्यपेक्षा न स्वीकर्तव्या, परन्तु एकार्थीभावः एव स्वीकर्तव्यः इति भाष्यकारमतं सिद्धम्.